गुरुभ्यो नमः। हरिः ओम्। वा एषः एष शिशीर्षति शिशीर्षति यः यः सङ्ग्रामम् सङ्ग्रामम् जिगीषति सङ्ग्राममिति सङ्ग्रामम् जिगीषत्यग्निः अग्निः खलु खलु वै वै देवानाम् देवानाम् वाजसृते वाजसृदग्निम् वाजसृदिति वाजसृते अग्निमेव एव वाजसृतम् वाजसृदग्निस्वेन वाजसृतमिति वाजसृतम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति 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 वाजम् वाजगुंहन्ति हन्ति वृत्रम् वृत्रम् जयति जयति तम् तम् सङ्ग्रामम् सङ्ग्राममथो सङ्ग्राममिति सङ्ग्रामम् अथो अग्निः अथो इत्यथो अग्निरिव इव न प्रतिधृषे प्रतिधृषे भवति प्रतिधृष इति प्रतिधृषे भवत्यग्नये अग्नये अग्निवते अग्निवते पुरोडाशम् अग्निवत इत्यग्निवते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यस्य यस्याग्नौ अग्नावग्निम् अग्निमभ्युद्धरेयुः अभ्युद्धरेयुर्निर्दिष्टभागः अभ्युद्धरेयुरित्यभिरुद्धरेयुः निर्दिष्टभागो वै निर्दिष्टभाग इति निर्दिष्टभागः वा एतयोरन्यः अन्यो निर्दिष्टभागः अनिर्दिष्टभागोऽन्यः अनिर्दिष्टभाग इत्यनिर्दिष्टभागः अन्यस्तौ तौ सम्भवन्तौ सम्भवन्तौ यजमानम् सम्भवन्ताविति सम्भवन्तौ यजमानमभि सम्भवतः भवतः सः स ईश्वरः ईश्वर आर्तिमार्तो आर्तोर्यते आर्तोरित्या अर्थो यदग्नये अग्नये अग्निवते अग्निवते निर्वपते अग्निवत इत्यग्निवते निर्वपति भागधेयेन
निर्वपतीति वपते भागधेयेनैव भागधेयेनेति भागधेयेन एवैनौ येनौ शमयति शमयति नात्मिम् आत्मिमा आर्चति पृच्छति यजमानः यजमानोऽग्नये अग्नये ज्योतिष्मते ज्योतिष्मते पुरोडाशम् पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यस्य यस्याग्निः अग्निरुद्धृतः उद्धृतो हुते उद्धृत इत्युद्धृतः अहुतेऽग्निहोत्रे अग्निहोत्रमुद्वायेत् अग्निहोत्र इत्यग्निहोत्रे उद्वायेदपरः उद्वायेदित्युद्वायेत् अपर आदीप्य आदीप्यानोद्धृत्यः आदीप्येत्यादीप्य अनोद्धृत्य इति अनोद्धृत्य इत्यनो उद्धृत्यः इत्याहुः आहुस्तत् तत्तथा तथा न कार्यम् कार्यम् यद्भागधेयम् भागधेयमभि भागधेयमिति भागधेयम् अभिपूर्वः पूर्वमुद्ध्रियते उद्ध्रियते किम् उद्ध्रियत इत्युते ध्रियते किमपरः अपरोऽपि अभ्युते उद्ध्रियेत ध्रियेतेति इति तानि तान्येव एवावक्षाणानि अवक्षाणानि सन्निधाय अवक्षाणानीत्यवक्षाणानि सन्निधाय मन्थेत् सन्निधायेति संनिधाय मन्थेदितः इतः प्रथमम् जज्ञे जज्ञे अग्निः अग्निः स्वात् स्वाद्योनेः योनेरधि अधिजातवेदाः जातवेदा इति जातवेदाः स गायत्र्या गायत्र्या त्रिष्टुभा त्रिष्टुभा जगत्या जगत्या देवेभ्यः देवेभ्यो हव्यम् हव्यम् वहतो वहतो प्रजानन् प्रजानन्निति प्रजानन्निति प्रजानन् इति छन्दोभिः छन्दोभिरेव छन्दोभिरिति छन्दःभिः एवैनम् येन स्वात् स्वाद्योनेः योनेः प्रजनयते जनयत्येषः एष वावसः सोऽग्निः
अग्निरिति इत्याहुः आहुर्ज्योतिः ज्योतिस्तो त्वयि वा अस्य परापतितम् परापतितमिति परापतितम् इति यदग्नये ज्योतिष्मते निर्वपति यते निर्वपतीति निवपति अस्य ज्योतिः परापतितम् तत् परापतितमिति परापतितम् तदेव अवरुन्धे रुन्ध इति रुन्धे वैश्वानरम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् वारुणम् चरुम् दधिक्राविण्णे चरुम् दधिक्राविण्ण इति दधिक्राविण्णे चरुमभिशस्यमानः अभिशस्यमानो यते अभिशस्यमान इत्यभिशस्यमानः यद्वैश्वानरः वैश्वानरो द्वादशकपालो भवति द्वादशकपाल इति द्वादशकपालः भवति संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निर्वैश्वानरः वैश्वानरः संवत्सरेणैव संवत्सरेणेति संवत्सरेण एवैनम् स्वदयते पापम् वर्णगो हते वारुणेनैव एवैनम् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावृण्णा पुनाति दधिक्रावृण्येति दधिक्रावृण्णा पुनाति हिरण्यम् दक्षिणा पवित्रम् वै हिरण्यम् पुनात्येव ह्येवैनम् येन आद्यमस्य अन्नम् भवत्येतामेव निर्वपेत् प्रजाकामः संवत्सरः प्रजाकाम इति प्रजाकामः संवत्सरो वै संवत्सर इति संवत्सरः वा एतस्याशान्तः
अशान्तो योनिम् प्रजायै पशूना प्रजायानिति प्रजायै पशूनान्निः निर्दहते दहति यः योऽलम् अलम् प्रजायै सन् प्रजाया इति प्रजायै सन् प्रजान्न प्रजामिति प्रजा न विन्दते यद्वैश्वानरः वैश्वानरो द्वादशकपालो भवति द्वादशकपाल इति द्वादशकपालः भवति संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरमेव संवत्सरमिति संवत्सरम् एव भागधेयेन शमयति भागधेयेनेति भागधेयेन शमयति सः अस्मै शान्तः योनेः प्रजामिति जनयति वारुणेनैव एनम् वरुणपाशान् मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावण्णा पुनाति दधिक्रावण्येति दधिक्रावण्णा पुनाति हिरण्यम् दक्षिणा पवित्रम् वै हिरण्यम् पुनात्येव एनम् विन्दते प्रजाम् वैश्वानरम् प्रजामिति प्रजा वैश्वानरम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् पुत्रे जाते यदष्टाकपालः अष्टाकपालो भवति अष्टाकपाल इत्यष्टाकपालः भवति गायत्र्यैव एनम् ब्रह्मवर्चसेन पुनाति ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन पुनाति यन्नवकपालः नवकपालस्त्रिवृता नवकपाल इति नवकपालः त्रिवृतैव त्रिवृते चित्रे वृता एव
एवास्मिन् अस्मिन् तेजः तेजो दधाति दधाति यत् यद्दशकपालः दशकपालो विराजा दशकपाल इति दशकपालः विराजैव विराजेति विराजा एवास्मिन् अस्मिन्नन्नाद्यम् अन्नाद्यम् दधाति अन्नाद्यमित्यन्न अद्यम् दधाति यत् यदेकादशकपालः एकादशकपालस्तृष्टुभा एकादशकपाल इत्येकादशकपालः तृष्टुभैव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् दधाति दधाति यत् यद्वादशकपालः द्वादशकपालो जगत्या द्वादशकपाल इति द्वादशकपालः जगत्यैव एवास्मिन् अस्मिन् पशून् पशून् दधाति दधाति यस्मिन् यस्मिन् जाते जात एतामिष्टिम् इष्टिर्निर्वपते निर्वपति भूतः निर्वपतीति निःवपति भूत एव तेजस्वी तेजस्यन्नादः अन्नाद इन्द्रियाणि अन्नाद इत्यन्न अदः इन्द्रियाणि पशुमान् पशुमान् भवति पशुमानिति पशुमान् भवत्यव अभवै वा एषः एष सुवर्गात् सुवर्गाल्लोकात् सुवर्गादिति सुवर्गात् लोकाच्छिद्यते छिद्यते यः यो दर्शपूर्णमासयाजी दर्शपूर्णमासयाजी सन् दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजी सन्नवाभास्याम् अमावास्याम् वा अमावास्यामित्यमावास्याम् वा पौर्णमासीम् वा पौर्णमासीमिति पौर्णमासीम् वातिपादयति अधिपादयति सुवर्गाय अधिपादयतेत्यपि पादयति सुवर्गाय हि सुवर्गायेति सुवर्गाय हि लोकाय लोकाय दर्शपूर्णभासौ दर्शपूर्णभासा विज्येते दर्शपूर्णभासामिति दर्शपूर्णभासौ युज्येते वैश्वानरम् युज्येते इति युज्येते वैश्वानरम् द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् वपेदमावास्याम् अमावास्याम् वा अमावास्यामित्यमावास्याम् वा पौर्णमासीम् पौर्णमासीम् वा पौर्णमा
मासीमिति पौर्णमासीम् प्रातिपाद्य अतिपाद्य संवत्सरः अतिपाद्येत्यतिपाद्य संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरम् संवत्सरमेव संवत्सरमिति संवत्सरम् एव प्रीणाति प्रीणात्यथो अथो संवत्सरम् अथो इत्यथो संवत्सरमेव संवत्सरमिति संवत्सरम् एवास्मै अस्मा उपदधाति दधाति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवर्गस्य लोकस्य समष्ट्यै समष्ट्या अथो समष्ट्या इति समष्ट्यै अथो देवताः अथो इत्यथो देवता एवान्वारभ्य सुवर्गम् अन्वारभ्येत्यनो आरभ्य सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकमेति वीरः वीरः वै वीरहेति वीरः वा एषः एष देवानायः योऽग्निम् अग्निमद्वासयते उद्वासयतेन उद्वासयत इत्युते वासयते न वै वा एतस्य ब्राह्मणाः ब्राह्मणा ऋतायवः पुरा ऋतायव इत्यृतायवः पुरान्नम् अन्नमक्षन् अक्षन्नाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्वैश्वानरम् वैश्वानरम् द्वादशकपालम् द्वादशकपालमग्निम् द्वादशकपालमिति द्वादशकपालम् अग्निवद्वासयिष्यन् उद्वासयिष्यन् यते उद्वासयिष्यन्नित्यते वासयिष्यन् यदष्टाकपालः अष्टाकपालो भवति अष्टाकपाल इत्यष्टाकपालः भवत्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षराः गायत्री गायत्रः गायत्रोऽग्निः यावानेव एवाग्निः अग्निस्तस्मै तस्मा आदित्यम् करोति करोत्यथो अथो यथा अथो इत्यथो यथा जनम् जनयते यते वसम्
अवसङ्करोति करोति तादृगे तादृगेव एव तत् तद्वादशकपालः द्वादशकपालो वैश्वानरः द्वादशकपाल इति द्वादशकपालः वैश्वानरो भवति भवति द्वादशमासाः मासाः संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरः खलु संवत्सर इति संवत्सरः खलु वै वा अग्नेः अग्नेर्योनिः योनिः स्वामेव एवैनम् येन योनिम् गमयते गमयत्याद्यम् आद्यमस्य अस्यान्नम् अन्नम् भवति वैश्वानरम् वैश्वानरम् द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् वपेन्मारुतम् मारुतकम् सप्तकपालम् सप्तकपालम् ग्रामकामः सप्तकपालमिति सप्तकपालम् ग्रामकाम आहवनीये ग्रामकाम इति ग्रामकामः आहवनीये वैश्वानरम् आहवनीय इत्याहवनीये वैश्वानरमधि अधिश्रयते श्रयति गार्हपत्ये मारुतम् गार्हपत्य इति गार्हपत्ये मारुतम् पापवस्य सस्य विधत्ये पापवस्य सस्येति पापवस्य सस्य विधत्ये द्वादशकपालः विधत्या इति विधत्ये द्वादशकपालो वैश्वानरः द्वादशकपाल इति द्वादशकपालः वैश्वानरो भवति भवति द्वादशमासाः मासाः संवत्सरः संवत्सरः संवत्सरेण संवत्सर इति संवत्सरः संवत्सरेणैव संवत्सरेणेति संवत्सरेण एवास्मै अस्मै सजातानिश्चावयते सजातानिति सजातान् श्रावयति मारुतः मारुतो भवति भवति मरुतः मरुतो वै देवानाम् विषः विशो देवविषेणैव देवविषेणेति देवविषेण एवास्मै अस्मै मनुष्यविषमिति मनुष्यविषम् रुन्धे सप्तकपालो भवति सप्तकपाल
कपाल इति सप्त कपालः भवति सप्तगणाः सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतः मरुतो गणशः गणश एव गणश इति गणशः एवास्मै अस्मै सजातानव सजातानिति सजातान् अवरुन्धे रुन्धे नोच्यमाने अनोच्यमानः अनोच्यमान इत्यनो उच्यमाने आसादयति सादयति विषम् विषमेव एवास्मै अस्मानुवर्त्मानम् अनुवर्त्मानम् करोति अनुवर्त्मानमित्यनुवर्त्मानम् करोतीति करोति आदित्यम् चरुम् चरुण्ये निर्वपेत् भवेत् सङ्ग्रामम् सङ्ग्राममपप्रयास्यन् सङ्ग्राममिति सङ्ग्रामम् उपप्रयास्यन्नियम् उपप्रयास्यन्नित्युपप्रयास्यन् इयम् वै वा अदितिः अस्यामेव एव पूर्वे प्रतिष्ठन्ते तिष्ठन्ति वैश्वानरम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् वपेदायतनम् आयतनम् गत्वा आयतनमित्यायतनम् गत्वा संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरः संवत्सरः खलु संवत्सर इति संवत्सरः खलु वै देवानामायतनम् आयतनमेतस्मात् आयतनमित्यायतनम् एतस्माद्वै वा आयतनात् आयतनाद्देवाः आयतनादित्यायतनात् देवा असुरान् अजयन् यत् यद्वैश्वानरम् द्वादशकपालम् निर्वपते द्वादशकपालमिति द्वादशकपालम् निर्वपति देवानाम् निर्वपतेति निःवपते देवानामेव एवायतने आयतने यतते आयतन इत्यायतने यतते जयति तदम् सङ्ग्राममेतस्मिन् सङ्ग्राममिति सङ्ग्रामम् एतस्मिन् वै वा
व्रजाते व्रजातेयः व्रजाते इति व्रजाते यो विद्विषाणयोः विद्विषाणयोरन्नम् विद्विषाणयोरिति विद्विषाणयोः अन्नमत्ते अत्ति वैश्वानरम् वैश्वानरम् द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् वपेद्विद्विषाणयोः विद्विषाणयोरन्नम् विद्विषाणयोरिति विद्विषाणयोः अन्नम् जग्ध्वा जग्ध्वा संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरस्वदितम् संवत्सरस्वदितमेव संवत्सरस्वदितमिति संवत्सरस्वदितम् एवात्ते अर्थिना नास्मिन् अस्मिन् मृजाते मृजाते संवत्सराय मृजाते इति मृजाते संवत्सराय वै संवत्सरायेति संवत्सराय वा एतौ एतौ सममाते अमातेयौ अमाते इत्यमाते यौ सममाते सममाते तयोः सममाते इति सममाते तयोर्यः यः पूर्वः पूर्वोऽभिद्रुह्यते अभिद्रुह्यदितम् अभिद्रुह्यतेत्यभिद्रुह्यते तं वरुणः वरुणो गृह्णाति गृह्णाति वैश्वानरम् वैश्वानरम् द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेत् वपेत् सममानयोः सममानयोः पूर्वः सममानयोरिति सममानयोः पूर्वोऽभिद्रुह्य अभिद्रुह्य संवत्सरः अभिद्रुह्येत्यभिद्रुह्य संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरम् संवत्सरमेव संवत्सरमिति संवत्सरम् एवाप्त्वा आप्त्वा निर्वरुणम् निर्वरुणम् परस्तात् निर्वरुणमिति वरुणम् परस्तादभिद्रुह्यते द्रुह्यति नैनम् येनम् वरुणः वरुणो गृह्णाति गृह्णात्याव्यम् आव्यम् वै वा एष प्रतिगृह्णाति गृह्णाति यः योगिम् अविम् प्रतिगृह्णाति प्रतिगृह्णाति वैश्वानरम् प्रतिगृह्णाति प्रतिगृह्णाति
गृह्णाति वैश्वानरं द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेते वपेदविम् अभिम् प्रतिगृह्य संवत्सरः प्रतिगृह्येति प्रतिगृह्य संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरः संवत्सरस्वदितामेव संवत्सरस्वदितामिति संवत्सरस्वदिता एव प्रतिगृह्णाते गृह्णाति नाव्यम् प्रतिगृह्णाते गृह्णात्यात्मनः आत्मनो वै वा एष माप्नोति यः उभयादत् प्रतिगृह्णात्यश्वम् प्रतिगृह्णातेति प्रतिगृह्णाति अश्वम् वा पुरुषम् वा वैश्वानरम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेते वपेदुभयादत् प्रतिगृह्य संवत्सरः प्रतिगृह्येति प्रतिगृह्य संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निर्वैश्वानरः वैश्वानरः संवत्सरस्वदितमेव संवत्सरस्वदितमिति संवत्सरस्वदितम् एव प्रतिगृह्णाति नात्मनः आत्मनो माप्नोति वैश्वानरम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपेते वपेत्सनिम् सनिमेष्यन् संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरो यदा खलु वै संवत्सरम् जनतायाम् संवत्सरमिति संवत्सरम् जनतायाम् चरत्यथ अथ धमार्गो भवति धमार्गैरि धमार्गः भवति यद्वैश्वानरम् द्वादशकपालम् निर्वपते
द्वादश कपालमिति द्वादश कपालम् निर्वपति संवत्सरसाताम् निर्वपतेति निःवपते संवत्सरसातामेव संवत्सरसातामिति संवत्सरसाताम् एव सनिमभि अभिप्रच्यवते च्यवते दानकामाः दानकामा अस्मै दानकामा इति दानकामाः अस्मै प्रजाः प्रजा भवन्ति प्रजा इति प्रजाः भवन्ति यः यो वै संवत्सरम् प्रयुज्य संवत्सरमिति संवत्सरम् प्रयुज्येति प्रयुज्य न विमुञ्चति विमुञ्चत्यप्रतिष्ठानः विमुञ्चतीति विमुञ्चति अप्रतिष्ठानो वै अप्रतिष्ठान इत्यप्रतिष्ठानः वै स भवति भवत्येतम् एतमेव एव वैश्वानरम् पुनः पुनरागत्य आगत्येत्यागत्य निर्वपेत् वपेद्यम् यमेव एव प्रयुङ्क्ते प्रयुङ्क्त इति प्रयुङ्क्ते तम् भागधेयेन भागधेयेनेति भागधेयेन विमुञ्चति प्रतिष्ठित्यै यया प्रतिष्ठित्या इति प्रतिष्ठित्यै यया रज्ज्वोत्तमाम् उत्तमामित्युत्तमाम् ताम् भ्रातृव्याय प्रहिणुयात् निरतिमेव अस्मै प्रहिणोति देवानाम् भगवो भगासि तत्त्वाविदुः फल्गुणेस्तस्य वित्ताय अस्मभ्यम् क्षत्रमजरगम् सुवीर्यम् गोमदश्वपदुपसन्नु देह भगवो दाता भगयित्प्रदाता भगवो देवी फल्गुणीराविवेश भगस्येत्तम् प्रसवङ्गवेम यत्र देवी स्वधमादम् मदेम हरिः ॐ श्रियः कान्ताय कल्याण निधये निधये श्री